सम्पुटं चैव विततं विस्तृतं तथा एकमुखं द्विमुखं त्रिमुखं चतुः पञ्चमुखं तथा खङ्मुखाधो मुखं चैव व्यापकञ्जलिकं तथा शकटं जमपाशं च ग्रथितं चोन्मुखोन्मुखं प्रलम्बं मुष्टिकं चैव मत्स्यः कूर्मो बाराहकं सिंहाक्रान्तं महाक्रान्तं मुद्गरं पल्लवं तथा। ई जप सँ पूर्व 24टा मुद्रा थिक। सुरभिः सुरभिः ज्ञान वैराग्यम योनिः शंखोथ पंकजम लिंगं निर्वाण मुद्रा च जपान्तेस्तौ प्रदर्शयेत्। ई जप के अंत में 8टा मुद्रा थी।